तृतीय अध्यायः कर्मयोगः। अर्जुन उवाच जायसे चेत् कर्मणस्ते मतबुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिमोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकोऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्तं मया नघ। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्ममणारभ्य निष्कर्म्य पुरुषो श्रुते न च सन्न्यासनादेव सिद्धि समाधि गच्छते न कश्चन क्षणमपि जातो तिष्ठत्य कर्म कृत कार्यते ह्यवशः कर्म सर्वे प्रकृतिजे गुणे। कर्म इन्द्रियाणि संयम्य आस्ते मनसा स्मरन् इन्द्रियार्थविमूढात्मा मिथ्याचारः उच्यते। यास्मिन्निन्द्रियाणि मनसा नियमारम्भ अर्जुन कर्म इन्द्रिय कर्मयोगम् असक्तः स विशिष्यते।